ॐ श्रीमहासरस्वत्यै नमः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। श्रीवेङ्कटेश्वरस्वामि अष्टोत्तरशतनामावली प्रारम्भः। ॐ श्रीवेङ्कटेशाय नमः। ॐ श्रीनिवासाय नमः। ॐ लक्ष्मीपतये नमः। ॐ अनामयाय नमः। ॐ अमृतांशाय नमः। ॐ जगद्वन्द्याय नमः। ॐ गोविन्दाय नमः। ॐ शाश्वताय नमः। ॐ प्रभवे नमः। ॐ शेषाद्रिनिलयाय नमः। ॐ देवाय नमः। ॐ केशवाय नमः। ॐ मधुसूदनाय नमः। ॐ कृष्णाय नमः। ॐ श्रीहरये नमः। ॐ ज्ञानपञ्जराय नमः। ॐ श्रीवत्सवक्षसे नमः। ॐ सर्वेशाय नमः। ॐ गोहलाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ गोपीश्वराय नमः। ॐ वैकुण्ठपतये नमः। ॐ अव्ययाय नमः। ॐ सुधातनवे नमः। ॐ यादवेन्द्राय नमः। ॐ नित्ययौवनरूपवते नमः। ॐ चतुर्वेदात्मकाय नमः। ॐ श्रीविष्णवे नमः। ॐ अच्युताय नमः। ॐ पद्मिनीप्रियाय नमः। ॐ धरापतये नमः। ॐ सुरपतये नमः। ॐ निर्विमलाय नमः। ॐ देवपूजिताय नमः। ॐ चतुर्भुजाय नमः। ॐ चक्रधराय नमः। ॐ त्रिधाम्ने नमः। ॐ त्रिगुणाय नमः। ॐ निर्विकल्पाय नमः। ॐ निष्कलङ्काय नमः। ॐ निरन्तराय नमः। ॐ निरञ्जनाय नमः। ॐ निर्नाशाय नमः। ॐ सद्गुणाय नमः। ॐ गदाधराय नमः। ॐ शारङ्गपानये नमः। ॐ नन्दकिने नमः। ॐ शङ्खधारकाय नमः। ॐ अनेकमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ कटिहस्ताय नमः। ॐ वरप्रदाय नमः। ॐ अनेकात्मने नमः। ॐ दीनबन्धवे नमः। ॐ आर्तलोकभयप्रदाय नमः। ॐ आकाशराजवरदाय नमः। ॐ योगिहृत्पद्ममन्दिराय नमः। ॐ दामोदराय नमः। ॐ जगत्पालाय नमः। ॐ पापघ्नाय नमः। ॐ भक्तवत्सलाय नमः। ॐ त्रिविक्रमाय नमः। ॐ शिंशुमाराय नमः। ॐ जटामकुटशोभिताय नमः। ॐ नीलमेघश्यामतनवे नमः। ॐ परञ्ज्योतिषे नमः। ॐ बिल्वपत्रार्चनप्रियाय नमः। ॐ जगद्व्यापिने नमः। ॐ जगत्कर्त्रे नमः। ॐ जगत्साक्षिणे नमः। ॐ जगत्पतये नमः। ॐ चिञ्चितार्थप्रदाय नमः। ॐ जिष्णवे नमः। ॐ दाशार्हाय नमः। ॐ दशरूपवते नमः। ॐ नित्यदृप्ताय नमः। ॐ निरुपद्रवाय नमः। ॐ हयग्रीवाय नमः। ॐ जनार्दनाय नमः। ॐ कन्याश्रवणतारेध्याय नमः। ॐ पीताम्बरधराय नमः। ॐ अनघाय नमः। ॐ वनमालिने नमः। ॐ पद्मनाभाय नमः। ॐ मृगयासक्तमानसायने नमः। ॐ अश्वारूढाय नमः। ॐ खड्गधारिणे नमः। ॐ धनार्जनसंसुखाय नमः। ॐ घनसारसन्मध्यकस्तूरितिलकोज्ज्वल ललाटाय नमः। ॐ शङ्खमध्योल्लन्नमदकिङ्किन्याढ्य करण्डकाय नमः। ॐ सच्चिदानन्दरूपाय नमः। ॐ जगन्मण्डलदायकाय नमः। ॐ यज्ञरूपाय नमः। ॐ यज्ञभोक्त्रे नमः। ॐ चिन्मयाय नमः। ॐ परमेश्वराय नमः। ॐ परमार्थप्रदाय नमः। ॐ शान्ताय नमः। ॐ श्रीपते नमः। ॐ दोर्दण्ड विक्रमाय नमः। ॐ परब्रह्मणे नमः। ॐ श्रीविभवे नमः। ॐ जगदीश्वराय नमः। ॐ शेषलीलाय नमः। ॐ श्रीमत्तिरुमलतिरुपति श्रीवेङ्कटेशाय नमः। ॐ माधवाय नमः। ॐ गोपालाय नमः। ॐ अमृताय नमः। ॐ श्रीवेङ्कटेश्वरस्वामी अष्टोत्तरशतनामावली समाप्तः।